भाषिका वयं भारतस्य जनाः भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं सम्प्रदायनिरपेक्षं लोकतन्त्रात्मकं गणराज्यं विधातुं तस्य समस्तान् नागरिकांश्च सामाजिकम् आर्थिकं राजनैतिकं च न्यायं विचारस्य अभिव्यक्ते आस्थाया धर्मस्य उपासनायाश्च स्वतन्त्रतां प्रतिष्ठाया अवसरस्य च समतां प्रापयतु तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकताया अखण्डतायाश्च सुनिश्चायिकं बन्धुतां वर्धयतु कृतदृढसङ्कल्पा अस्याम् अस्मदीयायां संविधानसभायाम् अद्य क्रिस्तीये नवचत्वारिंशत् अधिकं नवदशशतं तमे वर्षे नवम्बर् मासस्य षड्विंशतितमे दिनाङ्के षड् अधिकं द्विसहस्रतमे विक्रमसंवत्सरे मार्गशीर्षे